நீங்க மியூட்ல இருக்கீங்க ஸ்டார்ட் பண்ணுங்க ஓ ஸ்ரீ மாத்யமஹா குருஜி அக ஜானன பத்மார்த்தம் கஜான நமஹ ஹர்நிஷம் अनेक तंतम भक्तानाम एक तंतम उपासமஹே ஸ்ரீ மகா கணபதயே நமஹ गुरुवे सर्वलोकानां भिषैभवरोगिणां नतये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः अस्मत्कुरुचरणारविन्दाभ्यां नमः पीताम्बरं करविराजित करविराजितशङ्खुचक्रं कौमोदिकी सरसिजं करुणासमुद्रं राधासहायम् अतिसुन्दरमन्तहासं वादालयेषु मनिषं ॐ ओम् उपत्येटावदशगम् एवं मिट् आनन्दरूप बहवन्नयि देवतारे प्राप्ते प्रदीप्तभवदङ्गनिरीयमानैः गान्धीव्रजैरिवकनागनमण्डलैत्याम् आवृण्वती विररुचे किल वर्षवेला आसाशु शीतलतराशु भयोदतो यैः आशाशिधाप्तिविवसेषु च सज्जनेषु नैचाकरोदयविधौ निशिमध्यमायां क्लेशाबहस्रजगतां त्वमिह विरासीः नारायण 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 बाशा भी वब् बापृशास्पृशा वबुषा तदुषा विभूति उद्यत्किरीडकडकाङ्गदहारभासा शङ्करिवारि च कदा परिपासितेन मेहासितेन परिलेसितसुदुखेः सुखनिलीन विलासि लक्ष्मि मन्दासलक्षितकडाक्ष विमोक्ष भेदैः तन्मन्दिरस्य खलगं च कृतामलक्ष्मीम् उन्माचयन्निव विरेचित वासुदेव सौरिस्तु धीरमुनिमण्डलचेदशोभि दूरस्तिदम्बगुरुदीक्ष निजेक्षणाभ्याम् आनन्दपाष्प पुलकोत्कमकत्खदात्रः दुष्टावदृष्टिमगरन्तरशम्भवन्तं देवप्रसीदपरमपूरुषतापवल्ली निर्लूनि धात्र समनेत्र कलाविलासिन् खेता न मा गुरुकृपा गुरुभिकटाक्षैः इत्यादि तेन मुदितेन चिरं नुतोभूः मात्रा च नेत्रसलिलास्रिदगात्रवल्या सोऽस्रैरभिष्टुतगुणः करुणालयस्त्वम् प्राचीनजन्मयुगलं प्रतिबोद्यदाभ्यां मातुर्गिराततितमानुषबालवेषम् त्वत्प्रेरितस्तदनुनन्दधनूजया दनु ते व्यत्यासमारचयितुं सहिसूरुसूनुः त्वामस्तयोरदितचित्तविधार्यमार्यैः अम्बोरुहस्तकलहंस किशोरम्यं जाता ततापशुभत्मनियोगनिद्रा निद्राविमुद्रितमदाकृतपौरलोकं त्वत्प्रेरणा किमवचित्रमचेतनर्यत् त्वारे स्वयं व्यकटिसङ्कीणितैस्व शेषेण भूरिपनिवारित वारिनाद स्वैरं प्रदर्शित पतो मणिदीपदेन त्वां धारयन् सकुलु त्वमीश मम नाशय रोग वेगान् सर्वत्र गोविन्द नाम संकीर्तनं गोविन्दा गोविन्द ॐ नमो भगवते वासुदेवाय दशकमुपत् कृष्णावतारः आनन्दरूप भगवन् अयि देवदारे प्राप्ते प्रदीप्तपवतङ्कनिरीयमानैः कान्तिव्रजैरिव गणा गणमण्डलैत्याम् आवृण्वती विरुचे किल वर्षवेला आशासु सीतलतरासु भयोदतो यैः आशासीदाप्तिदिवसेषु ससज्जनेषु नैशाकरोतय ऋतौ निशिमध्यमाह्यां क्लेशाबहस्त्रिजगतां त्वमिहाविरासीः नारायण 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 बाल्यस्य ब्रूषापि बभुषा तदुषा विभूतिः उत्किरीडकडकाङ्कदहारभासा शङ्कारि वारिग वारिजगता परिपासिधेन मेहासिदेन परिलेशितसूतिकेः वक्षस्थली विलासिलक्ष्मी मन्दाक्षलक्षितकडाक्षविमोक्षभेतैकीं तन्मन्दिरस्य कलहंसकृतामलक्ष्मीम् उन्मार्जयन्निव विरेचितवासुदेव सौरिस्तुतीरमुनिमण्डलचेदसोऽपि दूरस्थिदम्बुरुदीक्षनिषेक्षणा निजे क्षणाभ्याम् आनन्दबाष्पुलगोद्गमगद्गदात्रः दुष्टावदृष्टिमहरन्तरसम्भवन्तम् देवप्रसीदपरपूरुषतापवल्ली निर्लूणि धात्रसमनेत्रकलाविलासिन् के धानपाकुरु कृपाक् इत्यादिदेन मुदितेन मात्रा च नेत्रसलिला श्रुतकात्रवल्या स्तोत्रैरभिष्टुदगुणकरुणालयस्त्वं प्राचीनजन्मयुगलं प्रतिबोध्यधाप्यां मादुर्किरा दधितमानुषबालवेशं वत्प्रेरिरस्तदनुनन्दतनूजया ते यत्या समारसयितुं श्वाम्हस्त योर अधितचित्त विधार्यमार्यैही अम्बोरु हस्तकलहं सकिचोररम्यं। जातातापसुपसत्मनियोग नित्रावि नित्रा मुत्रिदमदाखृत पौरलोकं। वत्प्रेरनात्कि विवचित्तमाचैडनैरत। द्वारैश्वयं यकडिसंकडदैशुखा� शेषेण वारिनात स्वैरं प्रदर्शितपतो मणिदीपितेन त्वां तारयन् सकलु धन्यस्ते सोऽयं त्वमीश मम नासहरोगवेहान् श्रीहरये नमः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा ॐ नमो भगवते वासुदेवाय